ॐ श्री गणेशाय नमः। श्री शाम्ब सदाशिवाय नमः। श्री अमरनाथाष्टकम् भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रम् भूताधिपं सकललोकपतिं सुरेशम् शार्दूलचर्मचितिभस्मविभूषिताङ्गम् नित्यं भजाम्यमरनाथमहं दयालुम्। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम्। व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम्। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम्। वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम् तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम्। भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रम् भूताधिपं सकललोकपतिं सुरेशम् शार्दूलचर्मचितिभस्मविभूषिताङ्गम् नित्यं भजाम्यमरनाथमहं दयालुम्। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः
संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम् व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम् वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम् तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम् आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम् हे पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम् भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम् गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम् गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम् व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम् वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम्
तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम् आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम् हे पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम् भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम् गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम् गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम् व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम् शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम् वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम् तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम् आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम् हे पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम् भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंस
सनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम् गौरीपतिं पशुपतिं वरदं त्रिनेत्रम् भूताधिपं सकललोकपतिं सुरेशम् शार्दूलचर्मचितिभस्मविभूषिताङ्गम् नित्यं भजाम्यमरनाथमहं दयालुम् गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम् व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम् शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम् वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम् तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम् आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम् हे पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम् भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम् गौरीपतिं पशुपतिं वरदं त्रिनेत्रम् भूताधिपं सकललोकपतिं सुरेशम् शार्दूलचर्मचितिभस्मविभूषिताङ्गम् नित्यं भजाम्यमरनाथमहं दयालुम् गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम् व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः
यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम् वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम् तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम् आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम् हे पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम् भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम् गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम् गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम् व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम् वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम् तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम् आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्
पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम्। भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम्। गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम्। व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुम्। शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम्। वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम् तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम्। आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम्। हे पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम्। भागीरथी सलिलसान्द्रजटाकलापम् सीतांशुकान्तिरमणीयविशालभालम् कर्पूरदुग्धहिमहंसनिभं स्वतोजम् नित्यं भजाम्यमरनाथमहं दयालुम्। गौरीपतिं पशुपतिं वरदं त्रिनेत्रं भूताधिपं सकललोकपतिं सुरेशं शार्दूलचर्मचितिभस्मविभूषिताङ्गं नित्यं भजाम्यमरनाथमहं दयालुम्।
गन्धर्वयक्षसुरकिन्नरसिद्धसङ्घैः संस्तूयमानमनिशं श्रुतिपूतमन्त्रैः सर्वत्र सर्वहृदयैकनिवासिनं तं नित्यं भजाम्यमरनाथमहं दयालुम् व्योमानिलानलजलावनिसोमसूर्य होत्रिभिरष्टतनुभिर्जगदेकनाथः यस्तिष्ठतीह जनमङ्गलधारणाय तं प्रार्थयाम्यमरनाथमहं दयालुं शैलेन्द्रतुङ्गशिखरे गिरिजासमेतं प्रालेयदुर्गमगुहासु सदा वसन्तम् श्रीमद्गजाननविराजितदक्षिणाङ्कं नित्यं भजाम्यमरनाथमहं दयालुम् वाग्बुद्धिचित्तकरणैश्च तपोभिरोग्रैः शक्यं समाकलयितुं न यदीयरूपम् तं भक्तिभावसुलभं शरणं नतानां नित्यं भजाम्यमरनाथमहं दयालुम् आद्यन्तहीनमखिलाधिपतिं गिरीशं भक्तिप्रियं हितकरं प्रभुमद्वयैकम् सृष्टिस्थितिप्रलयलीलमनन्तशक्तिं नित्यं भजाम्यमरनाथमहं दयालुम् हे पार्वती सवृषभध्वजशूलपाणे हे नीलकण्ठमदनान्तकशोभ्रमूर्ते हे भक्तकल्पतरुरूपसुखैकसिन्धो मां पाहि पाहि भवतो मरनाथ नित्यम्।